നന്നു അനയോരാഖ്യാതാർത്ഥത്വേ കിം മാനം പ്രതീതേർ ലക്ഷണയാ ആക്ഷേപാത് പ്രഥമാന്തപദാദ്വാ സംഭവാദിതി ചേത് അത്ര ഉച്യത്തെ. ആഖ്യാതാർത്ഥഃ ആഖ്യാതം നാമ തിങ് അത്ര അനയോഃ കർത്തൃകർമ്മണോഃ ആഖ്യാതാർത്ഥത്വേ കിം പ്രമാണം ഇതി പൂർവപക്ഷസ്യ അവതാരണം. പൂർവപക്ഷस्य अंशः अस्ति प्रतीतेः लक्षणया आक्षेपात् प्रथमान्तपदाद्वा संभवात्. अर्थात कर्मणः कर्तुः च लक्षणया आक्षेपात् प्रथमान्तपदाद्वा प्रतीतेः संभवात्. भाट्टमतानुसारेण लक्षणया प्रतीतिः भवति. यजति इत्यस्ति तर्हि यजति इति तिङ्पदमस्ति. तत्र आख्यातम् आख्यातार्थभावना इति ते वदन्ति मीमांसकाः. मीमांसकेषु भाट्टाः वदन्ति तत्र यजति इत्यत्र धातोः अर्थः अस्ति भावना. भावना अस्ति तर्हि भावना स्वयं न भवति इति तत्र लक्षणां स्वीकृत्य भावनायाः कर्ता आक्षिप्यते, तत्र स्वीक्रियते. लक्षणया प्रतीतिः भवति कर्तुः इति तेषां मतम्. पुनः प्राभाकराः वदन्ति यजति इति वयं वदामः तर्हि तत्र व्यापारः अस्ति. कर्तारं विना भावना न सम्भवति, क्रिया न सम्भवति इति कृत्वा कर्ता आक्षिप्यते. एवञ्च आक्षेपात् कर्तुः प्रतीतिः. नैयायिकाः वदन्ति देवदत्तः पचति. पचति इत्यत्र पचधातोः अर्थः अस्ति फलं व्यापारश्च. परन्तु व्यापारे कृतिः न अन्तर्भवति. कृतिः तिङर्थः. कृतिः पुनः कृतिमान् एव कर्ता भवितुम् अर्हति. चेतननिष्ठव्यापारः भवति कृतिः यत्नः. एवञ्च पचति इत्यत्र व्युत्पत्त्यनुकूलव्यापारानुकूलकृतिः अस्ति. तत्र कर्ता तिङ्प्रत्ययस्य अर्थः नास्ति इति ते वदन्ति नैयायिकाः. एवं तर्हि कथमर्थस्वीकारः? तत्र प्रथमान्तपदं देवदत्तः इति. एवञ्च देवदत्तः इति प्रथमान्तपदमस्ति इति कारणेन आकाङ्क्षायोग्यतादिवशात् तत्र संसर्गमर्यादावशात् संसर्गमर्यादया प्रथमान्तपदार्थः देवदत्तः कर्ता इति प्रतीतिः अस्ति. अतः तिङर्थः कर्ता इति न स्वीकर्तव्यम्. वैयाकरणैः तिङर्थः कर्ता. तत्र पचति देवदत्तः इत्यत्र तिङर्थः कर्ता.
पच्यते ओदनः इत्यत्र तिङर्थः कर्म। परन्तु नैयायिकानां मते तिङर्थः ओदनः इति प्रथमान्तपदात् संसर्गमर्यादया लिप्यते। तदानीम् एवं भवति तर्हि किमर्थम् आख्यातार्थत्वं कर्तृकर्मणोः स्वीकर्तव्यम्? पूर्वोक्तप्रकारेण अन्यथा कर्तृकर्मणोः प्रतीतेः। तत्र अस्माकं समाधानमस्ति। अत्र उच्यते लः कर्मणि च भावे च अकर्मकेभ्यः इति सूत्रमेव मानम्। अत्र हि चकारात् कर्तरि कृत् इति सूत्रोक्तं कर्तरि इत्यनुकृष्यते। एवं कर्तरि कृत् इति सूत्रात् कर्तरि इति च अनुकृष्य लः कर्मणि कर्तरि भावे च लः कर्मणि कर्तरि च सकर्मकेभ्यः भावे च अकर्मकेभ्यः इति लिप्यते। एवञ्च तत्सूत्रमेव अत्र प्रमाणमस्ति। अर्थात् लः लकारः कर्मणि भवति, कर्तरि भवति, भावे च भवति लकारः। एवं बोधकतारूपा शक्तिः प्रयोगे विद्यमानेषु तिङ्प्रत्ययेषु एव। अतः पचति इत्यत्र ति इति इत्यत्र कर्ता अर्थः अस्ति। एवञ्च तादृश तिङ्प्रत्ययस्थितस्य कर्तुः, तिङ्प्रत्ययार्थस्य कर्तुः लकारे आरोप्य व्यवहारः भवति लकारः कर्तरि। तद्वत् लकारः कर्मणि, लकारः भावे इत्यादि प्रयोगाः भवन्ति। अर्थात् बोधकतारूपा शक्तिः प्रयोगसमवायिषु एव। प्रयोगसमवायिषु नाम पचति, पच्यते इत्यादयः प्रयोगाः तेषु समवायिनः भवन्ति ये तिङ्प्रत्ययाः ते एव वस्तुतः बोधकाः। परन्तु तत्र विद्यमानबोधकत्वं तत् स्थानीभूतेषु कल्पितेषु लकारेषु प्रकल्प्य लकाराः विधीयन्ते। अतः लकारस्य यः अर्थः उक्तः पाणिनिना स अर्थः प्रयोगसमवायिषु तिङादिषु एवञ्च तिङ्प्रत्ययस्य अर्थः भवति कर्ता, तिङ्प्रत्ययस्य अर्थः भवति कर्म इति स्पष्टम्। एवञ्च बोधकतारूपां त्रिपादिनियुक्तशक्तिं तत्स्थानित्वेन कल्पिते लकारे प्रकल्प्य लकाराः कर्मणि कर्तरि भावे च अनेन विधीयन्ते। तत्र दृष्टान्तं स्थापयति। नकार औकार विसर्गादिनिष्ठां कर्मकरणादि बोधकताशक्तिमादाय शसादिविधानवत्। नकार इदानीं देवान् पश्यति इति वयं वदामः तर्हि तत्र देवान् इत्यत्र नकारः अस्ति। तस्य अर्थः कर्म। तद्वत् दण्डैः ताड्यते। दण्डैः इत्यत्र विसर्गः अस्ति। तत्र विसर्गस्य अर्थः कारणं भवति। एवञ्च
नकारनिष्ठ कर्मत्वं कर्म तद्वत् विसर्गनिष्ठ करणत्वम् एवञ्च करणशक्तिः एवञ्च कर्मबोधकत्वं नकारस्य देवानित्यस्य दण्डैः इत्यत्र विसर्गस्य अर्थकरणं तत् स्थानित्वेन प्रकल्प्यते शसादौ शस् प्रत्ययस्य कर्म अर्थः द्वितीयायाः कर्म अर्थः फिस् इति प्रत्ययस्य कारणमर्थः तृतीयायाः कारणमर्थः इति वयं वदामः परन्तु तद् वस्तुतः प्रयोगे विद्यमाने नकारे कर्मबोधकत्वं तद्वत् प्रयोगे विद्यमाने विसर्गे कर्णबोधकत्वम् अपि अस्ति तादृश प्रयोगे विद्यमाने नकारविसर्गादौ कर्मकरणादिशक्तिरस्ति इति कृत्वा तत्र शसादिविधानं भवति तद्वदेव अत्र लः कर्मणि च भावे च कर्मकेभ्यः इति विधानम् अतः लकारस्य आदेशभूतानामेव कर्ता कर्म इति अर्थः एवम् एव तत्र अस्माकं मतं तत्र नैयायिकादयः वदन्ति सूत्रे कर्तृकर्मपदे कर्तृत्वकर्मत्वपरे पूर्वोक्तं गोतमजैमिनीयवतं व्याख्यातुर्दूषितान् सिद्धान्तान् इत्युक्तं तत्र गौतमस्य अनुयायिभिः पाणिनिना कर्तरि इत्युक्तं कर्तरि इत्यस्य कर्तृत्वे इति अर्थः अस्ति इति ते वदन्ति कर्मणि इत्यस्य कर्मत्वे इत्यर्थः अतः सूत्रे कर्तृकर्मपदे कर्तृत्वकर्मत्वपरे अर्थात् कर्तरिकृते इत्यत्र कर्तृपदं कर्तृत्वबोधकं कर्मणि इत्यत्र लः कर्मणि च भावे च इत्यत्र कर्मणि इत्यस्य कर्मत्वे इत्यर्थः इति तेषां मतं तद् न च वाच्यं न च सूत्रे कर्तृकर्मपदे कर्तृत्वकर्मत्वपरे यदि तेषां मतेन कर्तृत्वं वयं स्वीकुर्मः तर्हि कर्तृत्वं किं तथा च कर्तृत्वं कृतिः कृतिः चेतनिष्ठव्यापारः कर्तृत्वम् एवञ्च यत्नः कर्मत्वञ्च फलम् एव अर्थः अस्ति इति शङ्क्यम् एवं नैयायिकैः यदुच्यते तद् न स्वीकर्तव्यं किं फलव्यापारयोर्थादुलभ्यत्वेन लकारस्य पुनस्तत्र शक्तिकल्पनायोगात् फलस्य व्यापारस्य च धात्वर्थत्वात् धातुना फलस्य लाभः फलं धातोः अर्थत्वेन लिप्यते व्यापारोऽपि धातोः अर्थः इति लिप्यते एवञ्च धातुलभ्यस्य पुनः लकारार्थत्वकल्पनम् अनुचितम् अतः फलं धातुलिभ्यं भवति व्यापारः धातुलिभ्यः भवति तत्वर्थः केवलम् आश्रयः तत्र आश्रयः तिङः अर्थः एवञ्च तिङः अर्थः आश्रयः इति कथं ज्ञायते लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रं तत्र कर्तरि सूत्रं कर्तरि इत्यनुगृह्य लकाराणां कर्ता अर्थः कर्म अर्थः इत्येव आशयात्